स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुराय त्रिविक्रमाय नमः वामनाय नमः अंजलिधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः दक्षिणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दक्षदाय नमः नारदमाय नमः सुदाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्री कृष्णाय नमः श्री कृष्ण परब्रह्मणे नमो नमः श्री कृष्णाय नमः श्री कृष्ण परब्रह्मणे नमो नमः ओम तिष्ठं दो भद्रदाराः देवामिभारकाः एतेषां विरोधिना ब्रह्मा कर्मसुमारभे बं भोः बं ममः बं सवः बं महः बं जनः बं दमः बं मृत्युबं दशद्रवणेन्यो भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा भोज्योतिर्धूमृतं ब्रह्मभवद्भवस्वरमभजमानस्य उपाट्टदक्षे द्वारादिरि परमेश्वर बुद्धिस्यादिरि परमेश्वर प्रीत्यर्थं सुभाभ्यां विवेशोग्नवर्देशुपादम्भोराज्ञा प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्पतमन्त्रे कलियुगे भरतवदजम्बोद्वीपे भरतवृषे भरतखण्डे मेरहर दक्षिण दिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णा गोदावरीयोर्मध्यप्रदेशे आन्ध्रप्रदेशे समस्त हरिहर गुरुब्राह्मण जरणधनदोषरे महाकाली महालक्ष्मी महासरस्वतीश्वरोपरि श्री चंडी वरदवद चामुंडेश्वरी देवतापीठ शरणधनदोस्फोटमानि व्यवहारगतान्तरमरणा प्रभवादि षष्ठी संवत्सरमध्ये श्री विश्वावसु नाम संवत्सरे उत्तरायणे पुंसरदो पुष्यमासे बहुलपक्षे चतुर्दश्यां वासरस्तु स्थिरवासरे शुभवासरे सुनक्षत्रे शुभयोगेषु वर्णेवं निर्विशेषण विशिष्टायां शोभतो श्रीमान् श्रीमतः गोत्रोद्भवस्य परमसुतगोत्रोद्भवस्यादिरे महाकाली महालक्ष्मी महासरस्वतीश्वरोपरि श्रीचण्डीवरदेवता चामुण्डेश्वरी देवताभ्यो नमः लोककल्याणार्थं भक्तजनानाम् इष्टकाम्यार्थसिद्ध्यर्थमश्चतमाञ्चतमानस्य परमसुतगोत्रोद्भवस्य अन्नपूर्णासुमृतकाशी विश्वेश्वर स्वामिनः लोककल्याणार्थं भक्तजनानाम् इष्टकाम्यार्थसिद्ध्यर्थमश्चतमाञ्चतमानस्य परमसुतगोत्रोद्भवस्य श्रीसिद्धिबुद्धिसमेत श्रीवरसिद्धिविनायकस्वामिनः सङ्कल्पकार्य దిగ్విజేతాభిత్యర్థమశ్చతమాంచతమానస్య గోత్రోద్భవస్య భక్తుల యొక్క గోత్రనామాలు చదువుతున్నాము. ముఖ్యమైనటువంటి విషయం ఏంటంటే ఇంటర్నెట్ సదుపాయం ఈరోజు సరిగ్గా లేనందున లైవ్ అనేటువంటిది ఇవ్వడం కొంచెం ఇబ్బందిగా ఉంటుంది. అందుకనే నేను ఇది గోత్రనామాలు ఈరోజు సంకల్పించినటువంటి కార్యక్రమంలో ప్రధానంగా గణపతి పూజ వరకు కూడా నేను ఇది రికార్డ్ చేస్తున్నాను. అలాగే గోత్రనామాలు చదువుతున్నాము. అందరూ కూడా శ్రద్ధగా విని మీ గోత్రనామాలు వచ్చినప్పుడు మమ అనుకోవాలి. ఈరోజు కార్యక్రమం అంతా కూడా మామూలు రికార్డ్ అయిన తర్వాత నేను వీడియోలు మాత్రమే అప్లోడ్ చేస్తున్నాను. రేపు మరలా యథావిధిగా లైవ్ అనేటువంటిది ప్రారంభమవుతుంది. ఈ విషయాన్ని అందరూ గమనించగలరు. ఓమశ్చతమాన్యతమానస్య గోత్రోద్భవస్య అస్తమాన్యతమానస్య కాశపసోదరవస్య పండి సీతామహాలక్ష్మీరామదేశ్య सह कुटुंबानां काश्यपसोदरवश्च गौरीदेवीनामधेयस्य चिरञ्जीवे चैतन्यसर्वनामधेयस्य धर्मधर्मसुधाराणि नाम्न्याः मीनाक्षी देवी वीरवेङ्कट नागदुर्ग महालक्ष्मीपाल नित्यसुरनामधेयस्य कमलसुरवश्च ग्राणप्रसोनामनाम्न्याः चिरञ्जीवे बाबुलूरि हनुमत अशोकनामधेयस्य धर्मपत्र्यानवर्णसहस्रनामधेयस्य वनिप्रहर्षनामधेयस्य धनुष्नामधेयस्य भारतवाचोद्भवस्य मलुकोट्ल ईश्वर सर्वनामधेयस्य धर्मपत्र्य लक्ष्मीप्रसन्ननाम्न्याः चिरञ्जीवे सायिनामधेयस्य आकाशनामधेयस्य अश्चतमान्यतमानवती ललितानाम्न्याचकडुम्बानमश्चतमान्यतमानस्य काश्यपसोदरवस्य पुण्यसत्य शिवरामकृष्ण सर्वनामधेयस्य धर्मवासवेनाम्न्याः चिरञ्जीवे श्रीनमकश्रीधरनामधेयस्य गौडमान भारतवाचोद्भवस्य आनन्दनामधेयस्य त्रिदलेख्यनाम्न्याः गौडमान काश्यपसोदरवस्य पुण्यसुब्रह्मण्य दीक्षितनामधेयस्य अनुपूर्णानाम्न्याः ऋतुसोदरवस्य धर्मकविरेतनामधेयस्य शारदादेवीनाम्न्याः संजनानामधेयस्य भारतवाचोद्भवस्य कृष्णवरप्रसादनामधेयस्य ध्यारकानामधेयस्य सागडमान गौडसोदरवस्य भावुलूरि वरलक्ष्मीनामधेयस्य भावुलूरि काशी विश्वनाथ शास्त्रनामधेयस्य धर्मदिनि गीतावाणीनाम्न्याः वरलक्ष्मी नागवर्षनामधेयस्य उमामहेश्वर कार्तिकेय सर्वनामधेयस्य श्रीकृष्णसुन्दरवस्य बालाचन्द्रसुन्दरनामधेयस्य भुजङ्गेश्वर सर्वनामधेयस्य काशसुन्दरवस्य सीतामहालक्ष्मीनामधेयस्य ऋषिकनामधेयस्य सुमेशनामधेयस्य भारतवाचोद्भवस्य सत्यवतीनामधेयस्य नागसूरि भणकुमारनामधेयस्य श्रीमती बालभारतीनाम्न्याः सिद्धार्थनामधेयस्य विक्रमसायनामधेयस्य काशसुन्दरवस्य नागमनोहरनामधेयस्य श्रीमती भवानीनाम्न्याः चिरञ्जीवे अश्वेश्वरनामधेयस्य अध्येश्वरनामधेयस्य साईबाबानामधेयस्य धर्मदिनि विजयानाम्न्याः गौतमसुन्दरवस्य नन्दिकामल्लिकार्जुनसर्वनामधेयस्य जानकी सत्यानाम्न्याः चिरनामधेयस्य रोहणनामधेयस्य गाजवसुन्दरवस्य ईश्वरप्रसादसर्वनामधेयस्य श्रीमती तेजस्विनी भ्रमराम्बिकानाम्न्याः चिरञ्जीवी हरिनागचन्द्रनामधेयस्य दिविशालाक्षनामधेयस्य भारतवाचोद्भवस्य वेङ्कटराघवाञ्जलिसर्वनामधेयस्य
सोम सूर्य कमलादेवी नाम्याः राजेश्वर वडकुवर्णमदेश्च कासतुर्वष्ट नीलकुवर्णमदेश्च द्रविड लक्ष्मी सरोजनाम्याः हेमांशु सुब्रह्मण्यनामदेश्च स्कन्धांशु सुब्रह्मण्यनामदेश्च काशीवसुद्रवश्च दक्षिणपुत्रमदेश्च द्रविड रङ्गकुमारनाम्याः चिरञ्जीवी सुब्रह्मण्य सर्वणमदेश्च द्रविड नागलक्ष्मी नाम्याः गौरी मंजुनाथ पवन कुमार सर्वनामदेश्च केशवमणि कार्तिकेय सर्वनामदेश्च सह कुटुम्बानां कौण्डिन्य सूत्रभश्च बालपुरे रामलिंगेश्वर सर्वनामदेश्च धर्मदिने पद्मानाम्याः चिरञ्जीवी सूर्यप्रकाश कुमार सर्वनामदेश्च चर्माण्यतमानश्च काशीवसुधरवश्च राय दुर्ग मिसोदरामदेश्च सुनीलनामदेश्च द्रविड संध्यानाम्याः चिरञ्जीवी ध्रुवानामदेश्च हर्षानामदेश्च द्रविड कुसुमाञ्जलिनाम्याः भारतवासुधरभश्च भारतधर्मदेश्च नागवेङ्कटवीरसायि फणिधर्मनामदेश्च बालवल्लीनाम्याः सह कुटुम्बानां नन्दीश्वरगर्भश्च वीरेशकुमारनामदेश्च द्रविड प्रशान्तिनाम्याः प्रणवनामदेश्च प्रणव अमृतेश्वरनामदेश्च चिरञ्जीवी वाग्देवीनामदेश्च सह कुटुम्बानां भरासुरगर्भश्च संगीतानाम्याः चिरञ्जीवी अफान्नामदेश्च धनियालनामदेश्च श्रीमते मरियम नामदेश्च हदीन्द्रनामदेश्च सौडमानं गणसुगर्भश्च भारतनामदेश्च भरतनामदेश्च श्रीधरनामदेश्च कासुरगर्भश्च कृष्णाधर्मनामदेश्च वीरभद्रमनाम्याः सौडमानं हिरवसुगर्भश्च सुब्बारामदेश्च श्रीदेवीनामदेश्च श्रीवत्सुगर्भश्च सत्यजितारामदेश्च धर्मपत्नीनामदेश्च कासुरगर्भश्च रामलक्ष्मीनामदेश्च त्रिशूलचक्रपति सर्वनामदेश्च कोणसुगर्भश्च सूर्यकुमारनामदेश्च सुनानाम्याः त्रिशूलगर्भश्च गायत्रीनाम्याः कासुरगर्भश्च सोमेश्वरनामदेश्च सूर्यकुमारनाम्याः सावडमान भरासुरगर्भश्च नीलकण्ठसत्य वनेन्द्रकुमार सर्वनामदेश्च धर्मपत्नी रेणुकासुतनाम्याः सौडमानश्च यजमान्यजमानश्च कौण्डिन्यसुगर्भश्च राजेश्वरनामदेश्च द्रविड वीरवेङ्कटसत्य सूर्यबद्धिण्ड्ल गंगा बाला त्रिपुरसुन्दरीनामदेश्च सौडमान कासुरगर्भश्च सत्यसुन्दर आदित्य साई कैलाश विनयकुमारनामदेश्च भद्रकालीनाम्याः सौडमानाम् अस्थितपाण्यमानश्च भट्टगोत्रवश्च राजेश्वरनामदेश्च द्रविड सुधाराणीनाम्याः आदित्यानामदेश्च द्रविड अनुराधानाम्याः चिरञ्जीवी प्रणवनामदेश्च रोहित राजेश्वरनामदेश्च धनपति साई प्रत्युषनाम्याः सौडमानं पैडबलगोत्रवश्च साई भन्यनामदेश्च साये शिरोमणिनाम्याः चिरञ्जीवी साई श्रीनामदेश्च सुब्रह्मण्यगोत्रवश्च शिवपाण्डुरङ्गप्रसादनामदेश्च श्रीमती कल्याणीनाम्याः परब्रह्मगोत्रस्थितपाण्यमानश्च गोत्रोद्भवश्च कंजरगोत्रवश्च हरिनाथनामदेश्च द्रविड पुष्करणीनाम्याः नागहरिनामदेश्च नागः श्रीनामदेश्च व्यापारः एच्&एच् असोसिएट्स् व्यापाराभिवृद्ध्यर्थं गीता असोसिएट्स् व्यापाराभिवृद्ध्यर्थमस्थितपाण्यमानश्च परब्रह्मगोत्रवश्च नारायणनामदेश्च द्रविड कमलादेवीनाम्याः सागरमानं कासुरगर्भश्च श्रीधरसर्वनामदेश्च कौसुगर्भश्च वाराणसी श्रीराघवधर्मनामदेश्च धर्मभद्रललिता मध्वादिनाम्याः चिरञ्जीवी कृष्णकार्तिकनामदेश्च जटिलगर्भश्च पुलिवीरराघवेनामदेश्च वेङ्कटेश्वरनाम्याः शिवनाग कालीबाबनामदेश्च हनुमान साईनामदेश्च साईलक्ष्मणामदेश्च श्रीवत्सुगर्भश्च कानालसरश्चन्द्रनामदेश्च द्रविड प्रगतिनाम्याः विरामनामदेश्च आराध्यानामदेश्च श्रीवत्सुगर्भश्च रवीन्द्ररावनामदेश्च द्रविड सुजातानाम्याः ऐश्वर्यानामदेश्च नित्यानामदेश्च सौडमानं झटमर्षगर्भश्च रविशंकरनामदेश्च धर्मधरी रमणनाम्याः संदीपवर्णनामदेश्च धर्मधरी गायत्रीनाम्याः ऋत्विकनामदेश्च श्रीहर्षनामदेश्च काश्यपतिगर्भश्च रावरवेङ्कटनागराजनामदेश्च सत्यवतीनाम्याः भास्कर झण्डवासनामदेश्च बाबनामदेश्च रियानामदेश्च किरिकुमारनामदेश्च भीनमेघनामदेश्च लोहितगर्भश्च विञ्जमोरवेङ्कटेश्वरनामदेश्च गोदादेवीनाम्याः चिरञ्जीवी मनमोहनामदेश्च धर्मनगोत्रगर्भश्च साईगौण्यनामदेश्च धर्मेन्द्रनाम्याः दम्पत्योः अन्योन्यदाम्पत्य सुवराट्यर्थं शीघ्रातिशीघ्रमे सुपुत्रा सत्सन्तानप्राप्त्यर्थमार्गणेगोत्रवश्च जयगुड नरेशवाग्नामदेश्च रञ्जितानाम्याः विजयनामदेश्च वृदानामदेश्च कलगोत्रवश्च विश्वेश्वर किशनमलिकनामदेश्च द्रविडे अन्वितानामदेश्च धाक्षनामदेश्च सह कुटुम्बानां इंगलगोत्रवश्च निष्कुरनामदेश्च द्रविड विजृम्भनाम्याः दातप्रसादनामदेश्च श्रीवाणीनामदेश्च श्रीजगलगोत्रवश्च वेंकट बालकृष्ण रावणदेश्च द्रविड काव्यानाम्याः धीरजनामदेश्च शरदनामदेश्च रटगोत्रवश्च शंकररावणदेश्च द्रविड मंजुरानाम्याः तेजनामदेश्च कौशिकगोत्रवश्च वंशीकृष्णनामदेश्च द्रविड अनपनाम्याः सत्यसाई षण्मुखे पावने कामाक्षनामदेश्च वसिष्ठगोत्रवश्च वीरादेवीनामदेश्च साईधर्मनामदेश्च राजपित साईऋत्विकनामदेश्च भारतवासगोत्रवश्च बालाजीरावणदेश्च द्रविड सुधाराणीनाम्याः श्रीमानामदेश्च गार्गगोत्रवश्च सन्तोषकुमारनामदेश्च द्रविड जयानाम्याः अक्षतानामदेश्च आचरनामदेश्च भारतवासगोत्रवश्च जन्मनामदेश्च द्रविड वाणीनाम्याः दिव्यानामदेश्च हरिदासगोत्रवश्च पदे अम्बरेशानामदेश्च द्रव्यानाम्याः सुब्रह्मण्यनामदेश्च द्रविड रेणुकानाम्याः यशस्वीरनामदेश्च वेङ्कट नगेश श्रीहर्षनामदेश्च भारतवासगोत्रवश्च सुधाकर रावनामदेश्च द्रविड प्रसुरनाम्याः प्रवीणकुमारनामदेश्च संगीतानामदेश्च आदित्य भरद्वाजनामदेश्च सायङ्कालगोत्रोद्भवश्च अम्बदेशरावनामदेश्च द्रविड ललिता कुलकर्णीनामश्च ललिता कुलकर्णीनामदेवत्याः पराशरमहर्षिगोत्रवश्च शारदानामदेश्च निरुद्रनामदेश्च कल्याणामदेश्च मार्कण्डेयगोत्रवश्च श्रीदेवीनामदेश्च किरणनामदेश्च जयकरनामदेश्च श्रीवत्सगोत्रवश्च जन्मसंदेश्च सुधाकरसर्वनामदेश्च श्रीनिवास सुधाकरसर्वनामदेश्च श्रीमते नागश्यामलानाम्याः चिरञ्जीवी श्रीधृत अमोघसर्वनामदेश्च चिरञ्जीवी षण्मुखा श्रीधरनामदेश्च रेणुकगोत्रवश्च परमा झांसीराणीनाम्याः चिरञ्जीवी शुभकुमारनामदेश्च शीघ्रमेव
कल्याण प्राप्त्यर्थमारटकर्मस्य वेङ्कटकृष्णारेड्डिनमदेस्य श्रीमती श्रीमतीनाम्याः सायनकण्ठनमदेस्य चिरञ्जीवः त्रिधान्यारेड्डिनामदेस्य श्रीमते भरतश्चतमान्यतमानस्य आरुणकर्मस्य वेङ्कटकृष्णारेड्डिनमदेस्य श्रीमती श्रीमतीनाम्याः चिरञ्जीवे सायनकण्ठनमदेस्य धर्मवती प्रत्युषाराम्याः चिरञ्जीवे त्रिधान्यारेड्डिनामदेस्य श्चतमान्यतमानस्य चिरञ्जीवः सायनकरेड्डिनामदेस्य सहकुटुम्बानमश्चतमान्यतमानस्य आस्तिदवान्यनस्य बबरलगद्रवस्य कोकुलसत्रडमस्य जमिनेन्द्ररेड्डिनमस्य दिलीपरेड्डिनमस्य चंद्ररेड्डिनमस्य मातृस्य आण्डवनाम्याः कुटुम्बनं गणुतुद्रवस्य सुधीरकुमारनमस्य जमिनेन्द्रलतारम्याः चिरञ्जीवारुष्णमस्य सारित्रमनमस्य रामकिशोरनमस्य धर्मनगोष्ठलगद्रवस्य रात्रारावणमस्य जमिने भालीनम्याः पवनमस्य जमिने सायन्तोषनमस्य देवदेवनमस्य निखिलेश्वरनमस्य पायलगद्रवस्य नागपोटचन्द्रनमस्य जमिने अरुणकुमारिणम्याः सतीश्चन्द्रनमस्य जमिने दीप्तिराम्याः चिरंजीवी हेमचंद्रनमस्य पुनीतरामदेस्य राजेशनमस्य जमिने दिव्यानाम्याः भागवतगद्रवस्य जयद्रनमस्य लतानम्याः कौशिकनमस्य हरदगद्रवस्य आकल रामशरणमस्य जमिने राधा जयलक्ष्मीनाम्याः मानसानमदेस्य पुष्पदेजनमदेस्य भारतवासगद्रवस्य शारदादेवनमस्य कृष्णप्रासर्वनमदेस्य श्रीमते हेमबिन्दुनामदेस्य चिरंजीवे जयधीर्वल्लभनमदेस्य श्रीरामविहारनमदेस्य काश्यपसगद्रवस्य रामाञ्जनेयसर्वनमदेस्य शैलजानम्याः मणिराजेश्वरसर्वनमदेस्य भारतवासगद्रवस्य मुनिपल्ले वासुदेवरावनमदेस्य श्रीमते वसुधारण्यः ऋषभंशनमदेस्य बुद्धभावनमदेस्य पारणगद्रवस्य वेङ्कटविकासनमदेस्य श्रीमते संगीतराम्याः प्रणवनमदेस्य कौशिकसगद्रवस्य रमले रघुरामसरसरनमदेस्य धर्मदे प्रबन्धिराम्याः मंजितरमदेस्य रुद्राक्षरनमदेस्य मातृस्य वेङ्कटरमणीनाम्याः कौशिकसगद्रवस्य वारणजर्वचन्द्रनमदेस्य सहकुटुम्बानां कासरसगद्रवस्य वीरवेङ्कटराग सत्य रविकुमारसर्वनमदेस्य दुर्गासरण्यनाम्याः हरणनमदेस्य वीरनाग शिवसाई सूर्यलक्ष्मी सार्धूलघ्नानमदेस्य अक्षरनमदेस्य वीरवेङ्कटनरसिंह एकदन्त शिवसाई षण्मुखसुन्दरभारते श्रीरामसर्वनमदेस्य सुब्रह्मण्यप्रसादनमदेस्य कौण्डिन्यसुन्दरमदेस्य कौण्डिन्यगोत्रमदेस्य अण्डरनमदेस्य सुरेशगौडनमदेस्य श्रीमती संज्ञानाम्याः वसिष्ठनमदेस्य भवश्चन्द्रनमदेस्य दोस्वलगोत्रमदेस्य वेङ्कट शिवरामनामदेस्य देवश्रीनामदेस्य रुद्रनाम्याः चिरञ्जीवी रेवाञ्जनमदेस्य अंजमनाम्याः व्यापारः कार्तिकेय किराणमक्षड व्यापाराभिवृद्ध्यर्थमस्तमान्यतमानस्य आवासलगोत्रमस्य विमलानाम्याः सुदर्शन नरसिंहनामदेस्य श्रीमती हेमलतानाम्याः प्रणवीनामदेस्य जानवीनामदेस्य दुर्मन हरितसगोत्रमस्य श्रीरामचन्द्रमदेस्य श्रीमती प्रभावतीनाम्याः सकुटुम्बानां विश्वाभद्र ऋषिगोत्रमस्य देवेन्द्राचरणमदेस्य श्रीमती निकितानाम्याः चिरञ्जीवी चन्द्रनामदेस्य प्रणवीनामदेस्य भारतवासगोत्रमस्य निभासकोडे रूप भ्रमराभिकानाम्याः चिरञ्जीवी नागशशिकलानामदेस्य सह कुटुम्बानां క్షేమస్థైర్యవిజయాభిహారోగ్యేశ్వర్యాభివృద్ధ్యర్థం అందరూ కూడా నమస్కారం చేసుకుంటూ చెప్పండి మమ అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ ఇహ జన్మని జన్మాంతరేషు బాల్య యవ్వన కౌమార వార్ధక వయో విశేషేషు రహసి ప్రకాశే చ జ్ఞాన అజ్ఞాన కృత పాపానాం సర్వేషాం పాపానాం నివృత్త్యర్థం మమ సంకల్పిత స్వకార్య వ్యవహార కార్య వృత్తి కార్య వ్యాపార కార్య ఉద్యోగ కార్య ప్రయత్నిత సంకల్పిత సకల కార్య దిగ్విజయ సిద్ధ్యర్థం ఆవయోః సకల గండ సకల దోష నిరుహరణార్థం మమ బాహ్య అంతర్గత గుప్త సకల శత్రుబాధ నివారణార్థం సకల విధ శత్రూన్ క్రియమాణ కరిష్యమాణ స్వయం కృత్యాది సకల మంత్ర యంత్ర తంత్ర శల్య విషమూలిక చూర్ణాది ప్రయోగబాధ నివారణార్థం మమ అన్నపూర్ణా సమేత కాశీ విశ్వేశ్వర అనుగ్రహ సిద్ధ్యర్థం చండీపీఠే చరణ సన్నిధౌ ఏతతు సంకల్పిత అష్టోత్తర శతదివస దీక్షాన్విత యథాశక్తి మహన్యాసపూర్వక ఏకాదశ ఆవరణ మహాలింగ
प्रस्थार स्थित अन्नपूर्णा समेत काशी विश्वेश्वर एकवार रुद्राभिषेक अर्चन पूजा अंगत्वेन ततु दीक्षा दिवसे पुष्यमास बहुल चतुर्दशी स्थिरवार प्रयुक्त दिवसेन अन्नपूर्णा समेत काशी विश्वेश्वर अनुग्रह प्रीतये यथाशक्ति महन्यासपूर्वक एकादशावर्ण महालिंग प्रस्थार लिंगार्चन अन्नपूर्णा समेत काशी विश्वेश्वर एकवार रुद्राभिषेक अर्चन पूजा अहम करिष्ये నమస్కారం చేసుకొని మీ మనసులో ఉన్న కోరికను ఆ యొక్క పరమేశ్వరుడు తెలిపి నమస్కారం చేసుకోండి. పూజాం కరిష్యాదోత్తదంగా గణారాధనం కరిష్యాదో నిర్విఘ్నోత్తర పరమావాప్త్యర్థం శ్రీ మహాగణాధి పూజాం కరిష్యాదదంగా కలశారాధనం కరిష్యేం పూర్ణకలసమాధాయ कलशं गंध पुष्पाक्षदेः अलंकृत्य हस्तेनाच्छाद्य कलशश्चमके रुद्रकण्ठे विष्णुसमाश्रितः मूले तत्रस्थितः ब्रह्मा मध्ये महात्रिगणाश्रिताः कुक्षोदु सागरः सर्वे सप्तद्वीपवसुन्धरा ऋग्वेदोदय यजुर्वेदस्सामवेदहितरमणः अङ्गैः सहिताः सर्वे कलशां समाश्रिताः ओम कलशे शुद्धावद पवित्रे वरदक्षिणे भक्ते ऋगेषु वर्तते आभोगायतुन्दुर्भं विस्पा भूतान्यप प्राणापा भपस्वाप नमाप मृतमाप सम्राडाप विराडाप स्वराडाप स्कन्दा गुस्त्याप ज्योति गुस्त्याप जोगुस्त्याप सत्यमाप स्तर्वा देवता आप अभोर्भवश्वराप ओम गंगे जीवने देवा गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु आयां दूषणे महागणाधिपति पूजार्थं दर्दक्षेकारकाः सर्वतीर्थानाभाष्य कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य अंबिका हृदयं भोजविकासो देकारिणि हेरं भागिदास्याय लम्बोधर्मोस्तुते गणपति बिम्बे पुष्पमे गौनिधाय ओम असुने देवनरस्मा सुक्षुप्रप्राणमेनो देहे भागं जोक्पस्येम जोरमुच्चं दामर्दे नलयान स्वस्ति अमृतं वै प्राणमगमाप प्राणादेव रास्थानमवपेदे स्वामिं दरोजगन्नाथायावत् भुजावदानकं तावत् तमृभावेन हरिद्रेस्मिन् सन्निधिं गुरु शिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं गुरु श्रीमहागणाधिपते नमो नमः इति ध्यायामि आवाहयामि नवरत्नायकतत् सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि शुद्धोदकस्नानम् आपोहिष्ठामि योभवस्तारभोर्जितधातन महेरणा यचक्षुदे योपस्वतभोरदस्तस्य भाजे देहनः कुचिदीर्पबादरः तस्मारङ्गभामभोजशिक्षया यजुर्वधः आपो जनीधा जनः शुद्धोदकस्नानं समर्पयामि स्नानानन्दर शुद्ध आचमनीयं समर्पयामि स्नानानन्दर शुद्ध आचमनीयं समर्पयामि अभिवस्त्रादोराण्यरुषाभिधेन सुदुघाः पूयमानः अभिचन्द्राभर्तवेन हिरण्याभ्यस्मान् रजनोदिवसमा श्रीमहागणाधिपते नमः वस्त्रार्थपुष्पान् समर्पयामि यज्ञोपवेदं परमं पवित्रं वरदापादेर्यत्सहस्रस्तादु आयुष्यमग्र्यमृतं च शुभ्रं यज्ञोपवेदं बलमस्तु तेजः यज्ञोपवेदानपुष्पान् समर्पयामि गन्धद्वारान्दरादर्शामृतपुष्टां गिरीशणि ईश्वरीं सर्वभूतानां तामेहपयेश्वरीं दिव्यश्री छन्दनं समर्पयामि आयनेदे बलनिर्वारोहं दुष्पणैः हताश्च पुनरेकानि सदृशगृहाय मे अलङ्करणार्थवक्षतैः पूजां पुष्पैः पूजयामि ॐ गं सुमुखाय नमः ॐ गं एकदन्ताय नमः ॐ गं कपिलाय नमः ओम गम लंबोदराय नमः ओम गम विकटाय नमः ओम गम विघ्नराजाय नमः ओम गम विनायकाय नमः ओम गम धूमकेतवे नमः ओम गम गणाधीक्षाय नमः ओम गम बालचन्द्राय नमः ओम गम गजाननाय नमः ओम गम वक्रतुण्डाय नमः ओम गम दूरपकरणाय नमः ओम गम हेरंभाय नमः ओम गम स्कन्दपुरुषाय नमः ओम गम सर्वसिद्धिप्रदायकाय नमः श्री महागणाधिपते नमः नानाविध परिमलपत्र दूर्वाक्षरपत्र पुष्पाणि पूजा समर्पयामि धूपम् आघ्रापयामि
ओम वनस्पतिं भवे विवेरणना गंधे सुसंजलः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृहीतां श्रीं महागणाधिपते नमो नमः धूपमाग्रापयामि स्वाध्यं द्रवृत संयुक्तं वह्निना योजितं प्रियं गृहाण मंगलम देवं द्रलोकदिवेदाभाय भक्त्या देवं हरेश्चा विदेवाय परमात्मने त्राहि मां नरघात् घोरा दिव्य रुद्रनमोस्तुते साक्षात् प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं शुद्धा आत्मनेयं समर्पयामि नैवेद्यं दधाति ओम भव शिवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अमृतवस्तुर्णवशे श्री महागणाधिपते नमोदरार्थम शुष्क द्राक्षफलं निवेदयामि ओम प्राणाय स्वाहा ओम वाणाय स्वाहा ओम यानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये पानीयं समर्पयामि अमृताभिदानं चित्राभूषणं समर्पयामि हस्तोपक्षणेन पादोपक्षणं पुनः राजवनीयं समर्पयामि भोगे वरिष्ठगर्भरेणागवल्लेदलरितमुक्ता पूर्णेन्दुमैक्तं ताम्बूलं मृदुवेदान्तु महागणाधिपते नमः मोगदवासरार्थं ताम्बूलार्थपक्षतान् समर्पयामि इत्युत्तर नीराजनं दधाति ओम हिरण्यवाहत्रपूर्णं दधाति बाधव्यो दानेदि एकदा ब्रह्मणमुपहरति एकदैव यजमान आयुष्येतो दधाति मङ्गलानि भवन्तु नित्यमङ्गलानि भवन्तु महागणाधिपते महानन्दगर्भमङ्गलविदेजो नीराजनं दर्शयामि नमस्कार प्रणव पार्वती पुत्र हर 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 महादेव हर जय बोलो गणेश भगवान की जय ओम समगस्ते गदंतश्च कपिलो गजकर्णिकः लंबोदरश्च वेंकटविघ्नराजो गणाधिपः धूमकेतुगणाध्यक्षपाल चंद्रो गजाननः वक्रतुंड शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशेतरनामानि पठे दुर्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्त्यर्दायिदयाघुतविजयविघ्ने वक्रतुण्डाय हेतुर्नो विघ्नप्रसुते आदुषिपः गणाधिपते नमः तव पादारविन्दयोः समर्पणति मन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणस्कारान् समर्पयामि छत्रं धारयामि चामरान् बीजमृत्यन्तरिजं गिदभिश्रापयामि आं धलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि मूषिकानारोहयामि समस्त मंत्रवज्रवक्त्रवज्र शास्त्रवज्र द्रव्योपचार सकल धर्मोपचार पूजायां समर्पयामि मन्त्रहीनं क्रियां भक्तिहीनं गणाधिपाय पूजितमया देव परिपूर्णदस्तेन ध्यानवाहनादि षोडशोपचार पूजित भगवान् सर्वात्मकः गणपति सुप्रीता सुप्रसन्नवरदा भवतु गणपति प्रदाधं भक्त्या शिरसा गृह्णामि सहस्रप्रमादेव शतमूला शताङ्कुरा सर्वगुणहृतमे पापं दूर्वा दुष्प्रणाशने मम गणपते अनुग्रह प्रसाद शुद्धेरस्तु यज्ञेन यज्ञमयदन्तु देवाः धर्मान् प्रथमान्यासनदेहनागं महिमानसनित्यपूर्वे साध्यासन्ति देवाः गणपदं यथास्थानं प्रवेशयामि शोभनार्थे क्षेमाय पुनरागमनाय च నమస్కారం చేసుకోండి ఇక్కడతోటి గణపతి పూజ అనేటువంటి కార్యక్రమం పరిపూర్ణమైంది ఇక మహాన్యాసము అదేవిధంగా ఆవరణార్చన అభిషేకాది అర్చనాది కర్తవ్యాలన్నీ కూడా యథావిధిగా జరుగుతాయి అయిపోయిన తర్వాత మరలా నేను అలంకారం అంతా అయ్యి అర్చన అయ్యే సమయంలో మళ్ళీ ఈ రికార్డు చేసి నేను మళ్ళీ దీంట్లోనే దాన్ని కలిపి నేను మీకు చూపించే ప్రయత్నం అయితే చేస్తాను రేపు మరలా యథావిధిగానే లైవ్ అనేటువంటిది ఉదయం ప్రారంభం అయిపోతుంది నమస్కారం చేసుకోండి హర